ಇದೀಗ ನಿಮ್ಮ ಮುಂದೆ ಪ್ರಸ್ತುತಪಡಿಸಲಿದ್ದೇವೆ ಸಂಸ್ಕೃತ ಚಾರುಚೇಷ್ಟಿತಂ ನಾಟಕ ಪ್ರತೀಕ್ಷಾ ಸಂಗಡಿಗರಿಂದ. वटस्य पत्रस्य पुटेशयानं बालमुकुन्दं मनसा स्मरामि बालमुकुन्दं मनसा स्मरामि बालमुकुन्दं मनसा ನಂದಗೋಕುಲಸ್ಯ ಮಾರ್ಗಃ ಏಕಸ್ಮಾತ್ ಮಾರ್ಗಾತ್ ವೃಂದಾ ನಂದ ಪ್ರವಿಶತ ಅನ್ಯಸ್ಮಾತ್ ಭಾಗಾತ್ ನೀಲಾ ಮಾಲಾ ಆಗಚ್ಚತ. विशेषः यशोदायाः गृहे तत्र कोऽपि विशेषः नास्ति. विशेषः अस्माकं गृहे अस्ति. कः विशेषः? भवतीं द्रष्टुं कोऽपि वरः आगच्छति वा? वरोऽपि नागच्छति, वराहोऽपि नागच्छति. तर्हि किम्? यशोदायाः प्रियपुत्रः अस्ति किल? का सा? कृष्णः वा? आम्, स एव. अद्यापि मम गृहम् आगतवान् आसीत्. किं? कृष्णः अद्य भवद्गृहम् आगतवान् आसीत् वा? सत्यम्, अद्यापि आगतवान्. सः चोरः. किं कृतवान् तत्र आगत्य? अद्य अम्मा दधिमतरं कृत्वा नवनीतं निष्पाद्य शिक्लायां स्थापितवती आसीत्. अनन्तरं ज्ञात्वा आगतमेव कृष्णस्य वानरसैन्यम्. आगतेन सैन्येन किं कृतं? तदा ठप् इति किञ्चिदपि विहाय सर्वं नवनीतं समापितम्. तदा भवत्यौ कुत्र गते? कार्याणि समाप्य अङ्गणे आस्व. अनन्तरं तदा ढप् इति शब्दः श्रुतः. आगत्य पश्यामः पुरतः नवनीतं पात्रं पतितम् अस्ति. पार्श्वे स्थितः हसति अयं चोरः. ततः किं कृतं भवत्या? बहुदिनः निरीक्षमाणः चोरः लब्धः इति तं गृहीतवती एव. गत्वा तस्य बन्धनं कृत्वा आगतवती अस्मि. वृन्दे, भवती असत्यं वदति. तत् कथम्? इदमिदानीं तं कृष्णं मम गृहे बद्धवती अस्मि. सत्यं वा? तस्य कारणतः मम गृहे अद्य क्षीरमेव नास्ति. तत् कथम्? अद्य प्रातः चोरः इव गोष्ठं प्रविष्टः. सः सर्वानपि वत्सान् रज्जुरहितान् कृत्वा क्षीरं पायितवान्. दोहनार्थं यदा गच्छामि तदा धेनुः मां पादेन प्रहरन्ति. तदा किं कृतं भवत्या? तदा गोष्ठस्य द्वारे चोरः इव स्थितः कृष्णः मया दृष्टः. नीलया सह तं गृहीत्वा तं बद्धवती अस्मि. नीलया सह तं गृहीत्वा तां बद्धवती अस्मि. तदेव यशोदा निवेदयितुम् आगत आव. अहो, विश्वसितुमेव न शक्यं खलु? नन्दे वृन्दे बाले नीले कथं सर्वापि अत्र कुत्र प्रस्थिताः? वयं यशोदायाः गृहं प्रति प्रस्थिताः. भवत्यौ आवामपि तत्रैव गच्छावः. किं भवत्यापि कृष्णः गृहे बद्धः वा? आम्, अत एव खलु गच्छावः. भवतां सर्वेषां भ्रान्तिः, सः मम गृहे बद्धः. सः चोरः मम गृहे बद्धः. भ्रान्ति भवत्योः. कृष्ण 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 रे चोर, कुत्र अस्ति भवान्? अस्माकं गृहे सर्वं क्षीरं पीतवान् खलु? एकवारं भवान् लब्धः चेत् अनेन तावत् बन्धनं करोमि. अरे सख्या, कथं सर्वम् अत्र? कृष्णः अत्र दृष्टः वा? तस्य कोलाहलं सोढुमेव न शक्यते. यशोदामेव निवेदयामः. किं कृष्णः तत्रापि आगतः वा? आगच्छन्तु. सर्वाः मिलित्वा यशोदायाः गृहं गत्वा तां निवेदयामः. पश्यामः यशोदा किं करोति इति. अस्तु, तथैव कुर्मः. गच्छामः. द्वितीयं दृश्यं यशोदा दधिमथनमग्ना अस्ति. सख्या प्रविशन्ति. यशोदे, यशोदे, ओ नन्दे,
अस्माकं गोष्ठे सर्वान् वत्सान् रज्जुहीनान् कृतवान् अयं दुष्टः अतः अद्य एकापि धेनुः क्षीरं न ददाति। सत्यं वा? मम गृहे निष्पादितं दरितेन निःशेषं समापितम्। आं? कुत्र स्थितः चोरः? मम गृहे सर्वं क्षीरं पीतवान्। किं वदन्ति भवत्यः? सः कुत्रापि न गतवान् एव। अत्र कथं भवति सः? अद्य मम गृहे बद्धः अस्ति सः। मम गोष्ठे एव बद्धः अस्ति सः। अस्माकं गृहे बद्धः अस्ति सः। सर्वेषां गृहे कथं भवितुं शक्नोति सः? वञ्चकः अस्माकं गृहात् क्षीरं पीत्वा धावितवान् अस्ति। किमिदं भोः? एकैकपि कृष्णः मम गृहे बद्धः इति वदति? भवती अत्रैव तिष्ठतु, वयं गृहं गत्वा कृष्णम् अत्रैव आनयामः। रात्रौ सुप्तः कृष्णः इतोपि न उत्थितवान् एव। कथं तम् आनयन्ति भवत्यः? अहं तम् अत्रैव आह्वयामि किम्? आह्वयतु आह्वयतु, अस्माकं गृहे बद्धः सः। कथम् अत्र आगच्छति पश्यामः। कृष्ण, ओ कृष्ण, मम पुत्र आगच्छतु अत्र।